श्रीमहागणपतिसहस्रनामस्तोत्रम् मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर ब्रह्मोवाच देवः पूर्वं पुरारातिः पुरत्रयजयोध्यमे अनर्चनात् गणेशस्य जातो विघ्नाकुलः किल मनसा स विनिर्घाय दर्दृशे विघ्नकारणो महागणपतिं भक्त्या समभ्यर्च्यन्त्यताविधि विघ्नप्रशमनोपायम् अपृच्छद परिश्रमम् सन्तुष्टः पूजया शम्भो महागणपतिः स्वयं सर्वविघ्नप्रशमनं सर्वकामफलप्रदम् ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत् अस्य श्रीमहागणपतिसहस्रनामस्तोत्रमालामन्त्रस्य गणेशऋषिः महागणपतिर्देवता नानाविधानि छन्दांसि हुं इति बीजं तुङ्गम् इति शक्तिः स्वाहा शक्तिरिति कीलकम् सकलविघ्नविनाशनद्वारा श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः गणेश्वरो गणक्रीडयित्यङ्गुष्ठाभ्यां नमः कुमारगुरुरीशान इति तर्जनीभ्यां नमः ब्रह्माण्डकुम्भचिद्भ्योमेति मध्यमाभ्यां नमः रक्तो रक्ताम्बरधर इत्यनामिकाभ्यां नमः सर्वसद्गुरुसंसेव्य इति कनिष्ठिकाभ्यां नमः लुप्तविघ्नस्वभक्तानाम् इति करदलकरपृष्ठाभ्यां नमः छन्दश्चन्दोद्भव इति हृदयाय नमः निष्कलो निर्मल इति शिरसे स्वाहा सृष्टिस्थितिलयक्रीड इति शिखायै वषट् ज्ञानं विज्ञानमानन्द इति कवचाय हुम् अष्टाङ्गयोगफलभृत् इति नेत्रत्रयाय वौषट् अनन्तशक्तिसहित इत्यस्त्राय पट् भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानो गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरगशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। श्रीगणपतिरुवाच गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो मगोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुगो लम्बकर्णो महाबलः नन्दनो लम्पटो भीमो मेघनादोद्गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो गणासनः कुमारगुरुरीशानपुत्रो मूषकवागणः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवागणो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितोमितः कूष्माण्डसामसम्भूतिः दुर्जयो दुर्जयो जयः भूपतिर्भुवनपतिः भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिगुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रियः जड्डराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुको सलिलः पूषदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदक्कुलपावनः किरीटी कुण्डली आरी वनमाली मनोमयः वैमुख्यातदैत्यश्रीपादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेकली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः स्वरूपः सर्वनेत्रादिः वासो वीरासनश्रियः
पीताम्बरः कण्ठरथः कण्ठवैशाखसंस्थितः चित्राङ्गश्यामदशनो बालचन्द्रो विर्भुजः योगाधिपस्तारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयः स्थिरो गजपतिर्ध्वजी देवदेव स्मरः प्राणदीपको वायुकीलकः विपश्चित्वरदो नादो नादभिन्नमकाचलः वरागरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्रोद्भवः शम्भुकोपः शम्भुहास्यभूगो शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो मकानादो गिरिवश्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्ध्ना ककुप्श्रुतिः ब्रह्माण्डकुम्भचिद्व्योम बालः सत्यशिरोरुगः जगज्जन्मलयोन्मेष निमिषोऽज्ञर्कसोमदृक् गिरीन्द्रैकरदो धर्मा धर्मोट्टः सामबृंहितः ग्रहक्षदशनो वाणी जिह्वा वासवनासिकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलां च सोमार्क घण्टो रुद्रशिरोदरः नदीनदभुजः सर्पाङ्गुलीकानकः व्योमनाभिश्रीकृतयो मेरुपृष्ठोर्नदोदरः कुक्षिस्तयक्षगन्धर्वरक्षक्किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलो रुद्रः सजानुकः पातालजङ्गो मुनिपात्कालाङ्गुष्ठस्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्खेली सरोवरः सद्भक्तध्याननिकटः पूजावारिनिवासितः प्रतापी काश्यपो मन्ता गणको विट्टपी बली यशस्वी धार्मिको जेता प्रथमः प्रथमेश्वरः चिन्तामणिद्वीपपतिकी कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धतपदो ज्वालिनी मौलिमादितः नन्दानन्दितपीठश्रीभोगदो भूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यानित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्युम्बजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्पः संवृतपार्निशः पीनजङ्गसृष्टजानुगो स्थूलोरुप्रोन्नमत्कटिकी निम्ननाभिस्थूलकुक्षिकी पीनभक्षा बृहद्भुजः पीनस्कन्दः कम्बुकण्ठो लम्बोट्टो लम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुगो ऋष्वनेत्रत्रयशोर्पकर्णो निबिडमस्तकः स्तम्भकाकारकुम्भाग्रो रत्नमौलिनिरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकपटः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धकः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमाला विभूषणः रक्तेक्षणो नक्तकरो रक्तताल्वोट्टपल्लवः श्वेतश्वेताम्बरधरः श्वेतमाला विभूषणः श्वेतादपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणो सर्वदेववरशार्गी बीजपूरी गदाधरः शुभाङ्गोलोकसारङ्गकः सत्तुस्तन्तुवर्धनः किरीटी कुण्डली आरी वनमाली शुभाङ्गदः इक्षुसापदरशूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशालिकी मञ्जरी वृत्स स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्री कम्बुधरो विदुदाङ्कुशमौलकः करस्ताम्रफलश्चूत कलिकाभृत्कुटारवान् पुष्करस्थ स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः
महालक्ष्मी प्रियतमगा सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वांगो दक्षिणो मामगेश्वरः मगीवराग वामांगो रतिकंदर्प पश्चिमः आमोदमोद जनगा सप्रो प्रमोद प्रमोदनः संवर्धितमगा वृद्धिगी वृद्धिः सिद्धि प्रवर्धनः दंत सौमुख्य सुमुखः कांतिकंदलिताश्रयः मदनावत्याश्रितांग्री कृतवैमुख्य दुर्मुखः विघ्नसंपल्लवः पद्मः सर्वोन्नतमदद्रवः विघ्नकृन्निम्न चरणो द्रवीणी शक्तिसत्कृतः तीव्रा प्रसन्न नयनो ज्वालितैकदृक् मोगिनी मोगनो भोगदागिनी कान्तिमण्डलः कामिनी कान्तवक्रश्री अधिष्ठित वसुन्धरः वसुधारामदोन्नादो महाशङ्कनिधिप्रियः नमत्पशुमतीमाली मगापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्यगा शोचिष्केशकृदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वदृक् ऐरावतादि सर्वाशा वारणो वारणप्रियः वज्राद्यस्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजयावहः अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासगा शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः ज्ञानाश्रयक्रियाधार इच्छाशक्तिनिषेवितः शुभगा संसृतपदो ललिताश्रयः कामिनी पालनः कामकामिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणकः स्वाशाशक्तिकस्कीलकः अमृताब्धिकृतावासो मदगूर्णितलोचनः उच्चिष्टोच्चिष्टगणको गणेशो गणनायकः सार्वकालिकसंसिद्धिः नित्यसेव्यो दिगम्बरः अनपायोऽनन्तदृष्टिः अप्रमेयो जमामरः अनाविलो प्रतिगतिः अच्युतो अमृतकक्षरः प्रतक्योक्षयोज्जय्यो अनाधारो नामयो ललः अमेयसिद्धिरद्वैतम् अघोरो अग्निसमाननः अनाकारोऽब्धिभूम्यग्निबलग्नो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जितः आकुकेतन आशापूरक अकुमकोरतः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्री ऋक्षुचापणसेवितः इन्द्रगोपसमानश्री इन्द्रनीनिलसमुद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इद्मप्रिय इडाभाग इडावाणिन्दिवा प्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानप्रिय ईतिगा ईशानात्रयकल्पान्त ईगामात्रविवर्जितः उपेन्द्र उडुबृन्मौली उडुनाथकरप्रियः उन्नतानन उत्तुंग उदारस्तदशाग्रणीः ऊर्जस्वानूष्मलततः ऊहापोगस्तुरासदः ऋक्यजुस्सामनयन ऋद्धिः समर्पकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां लुप्तस्त्रीर्विमुखाचार्णां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपातकृतासनः एदिताखिलदैत्यश्री एदिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः ऐरम्बमदसमोन्मेष ऐरावतसमाननः ओङ्कारवाच्य ओङ्कार ओजस्वान् ओषधीपतिः औदार्यनिधिरौदत्य धैर्य औन्नत्यनिस्समः अंकुशस्वरनागानाम् अंकुशाकारसंस्थितः अस्समस्तविसर्गाणां पदेषु परिकीर्तितः कमण्डलुधरकल्पः कपर्दीकलपाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः
कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेककपिलः कटककटिसूत्रभृत् कर्वखड्गप्रियः खड्गः कान्तान्तस्तकनिर्नलः कल्पाटशृङ्गनिलयः कट्वाङ्गीकदुरासदः गुणाढ्योगगणो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाद्युक्तो गुरुगम्यो गुरुर्गुरुगु घण्टागर्गरिकामाली गटुकम्बो गटोदरः ङकारवाच्यो ङाकारो ङकाराकारशुण्डभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिश्चर्वण्णलालसः छन्दश्चन्दोपवश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्योनि जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो जप्यो जिह्वा सिंहासनप्रभुः स्रग्मकण्डोलसद्धान ञङ्कारिभ्रमराकुलः टङ्कारस्पारसंरावाष्टकाङ्गरमणिनूपुरः तद्वयी पल्लवान्तस्त सर्वमन्त्रेषु सिद्धितः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः धक्कानिनादमुदितो ढौङ्गो डुण्डिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वत्पदनिरूपितः तारकान्तरसंस्थान तारकस्तारकान्तकः स्थाणुस्ताणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमदनो धाता दानं दमोदया दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणधारणः दंश्रालग्नद्वीपकटो दैवार्तनृगजाकृतिः धनं धनपतिर्बन्धुगो धनदो धरणीधरः ध्यानैकपकटोऽध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेलकः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दगा पुराणपुरुषोत्तमः पद्मप्रसन्नवदनगा प्रणताज्ञाननाशनः प्रमाणप्रत्ययातीतगा प्रणतार्तिनिवारणः पणिहस्तः पणिपदिः पूत्कारः पणितप्रियः बाणार्चित्ताङ्घ्रियुगलो बालकेली कुतूकली ब्रह्मब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहत्नादाग्रचीत्कारो ब्रह्माण्डावलिमेकलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रोपयापः भगवान् भक्तिसुलभो भूतितो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः मेघलागीश्वरो मन्दगतिर्मन्दविवेक्षणः मगाबलो मगावीर्यो मगाप्राणो मगात्मनाः यज्ञो यज्ञपतिर्यज्ञज्ञोक्ता गोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रिय रस्यो रञ्जको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्को लड्डुकप्रियः लासप्रियो लास्यपरो लाभृकल्लोकविश्रुतः वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुगो विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवस्मन्बन्धनो विश्वाट्घोरो विश्वेश्वरो विभुः शब्दब्रह्म समप्राप्यका शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयका शरण्यः शम्भरेश्वरः षड्ऋतुकुसुमक्ष्मी षडाधारः षडक्षरः संसारवैद्यसर्वज्ञः सर्वभेषजभेषभम् इति श्रीविनायकपुराणे उपासनाकण्ठे ईश्वरगणेशसंवादे गणेशसहस्रनामस्तोत्रं नाम षट्चत्वारिंशः अध्यायः सम्पूर्णम्।